ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शाङ्कर भाष्यम् नवमोऽध्यायः। अष्टमे नाडीद्वारेण धारणायोगः सगुणः उक्तः। तस्य च फलम् अग्न्यर्चिरादिक्रमेण कालान्तरे ब्रह्मप्राप्तिलक्षणम् एव अनावृत्तिरूपं निर्दिष्टम्। तत्र अनेन एव प्रकारेण मोक्षप्राप्तिफलम् अधिगम्यते न अन्यथा इति तद् आशंका व्याविवर्तयिषया श्रीभगवान् उवाच। तद् आशंका व्याविवर्तयिषया श्रीभगवान् उवाच। श्रीभगवानुवाच। इदं गुह्यतमम् इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। इदं ब्रह्मज्ञानं वक्ष्यमाणम् उक्तं च पूर्वेषु अध्यायेषु तत् बुद्धौ सन्निधीकृत्य इदम् इत्याह। तु शब्दः विशेषनिर्धारणार्थः। इदम् एव तु सम्यक् ज्ञानं साक्षात् मोक्षप्राप्तिसाधनं वासुदेवः सर्वम् इति। आत्मा एव इदं सर्वम् एकमेवाद्वितीयम् इत्यादि श्रुतिस्मृतिभ्यः नान्यत्। अथ ते ये अन्यथातो विदुः अन्यराजानः ते क्षय्यलोका भवन्ति इत्यादि श्रुतिभ्यश्च ते तुभ्यं गुह्यतमं गोप्यतमं प्रवक्ष्यामि कथयिष्यामि अनुसूयवे अनुसूय अनुसु असूय असूयारहिताय। किं तत् ज्ञानं किं विशिष्टं विज्ञानसहितम् अनुभवयुक्तं यत् ज्ञात्वा प्राप्य मोक्षसे अशुभात् संसारबन्धनात्। तच्च राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। राजविद्या विद्यानां राजा दीप्यतिशयवत्वात्। दीप्यते हि इयम् अतिशयेन ब्रह्मविद्या सर्वविद्यानां तथा राजगुह्यं गुह्यानां राजा। पवित्रं पावनम् इदम् उत्तमं सर्वेषां पावनानां शुद्धिकारणं ब्रह्मज्ञानम् उत्कृष्टतमम् अनेकजन्मसहस्रसञ्चितम् अपि धर्माधर्मादिसमूलं कर्म क्षणमात्रात् एव भस्मीकरोति इति। अतः किं तस्य पावनत्वं वक्तव्यम्। किञ्च प्रत्यक्षावगमं प्रत्यक्षेण सुखादेः इव अवगमः यस्य तत् प्रत्यक्षावगमम् अनेक गुणवतः अपि धर्मविरुद्धत्वं दृष्टं न तथा
आत्मज्ञानं धर्मविरोधी किन्तु धर्म्यं धर्मादनपेतं धर्मात् अनपेतम् एवमपि स्यात् दुःखसम्पाद्यम् इति अतः आह सुसुखं कर्तुं यथा रत्नविवेकविज्ञानं तत्र अल्पायासानाम् अन्येषां कर्मणां सुखसम्पाद्यानाम् अल्पफलत्वं दुष्कराणां च महाफलत्वं दृष्टम् इति इदं तु सुखसम्पाद्यत्वात् फलक्षयात् वेति इति प्राप्ते आह अव्ययम् इति न अस्य फलतः कर्मवत् व्ययः अस्ति इति अव्ययम् अतः श्रद्धेयम् आत्मज्ञानं ये पुनः अश्रद्दधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारसागरा मृत्युसंसारवर्त्मनि अश्रद्दधानाः श्रद्धाविरहिताः आत्मज्ञानस्य धर्मस्य अस्य स्वरूपे तत्फले च नास्तिकाः पापकारिणः असुराणाम् उपनिषदम् देहमात्रात्मदर्शनम् एव प्रतिपन्नाः असुप् असुप्तृपः असुतृपः पापाः पुरुषाः अश्रद्धधानाः परन्तप अप्राप्य मां परमेश्वरम् मत्प्राप्तौ नैव आशंका इति मत्प्राप्ति मार्गभेद भक्तिमात्रम् अपि अप्राप्य इत्यर्थः निवर्तन्ते निश्चयेन वर्तन्ते क्व मृत्युसंसारवर्त्मनि मृत्युयुक्तः संसारः मृत्युसंसारः तस्य वर्त्म नरकतिर्यगादि प्राप्तिमार्गः तस्मिन् एव वर्तन्ते इत्यर्थः स्तुत्या अर्जुनम् अभिमुखीकृत्य आह मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः मया मम यः परः भावः तेन ततं व्याप्तं सर्वम् इदं जगत् अव्यक्तमूर्तिना न व्यक्ता मूर्तिः स्वरूपं यस्य मम सः अहम् अव्यक्तमूर्तिः तेन मया अव्यक्तमूर्तिना करणागोचरस्वरूपेण इत्यर्थः तस्मिन् मयि अव्यक्तमूर्तौ स्थितानि मत्स्थानि सर्वभूतानि ब्रह्मादीनि स्तम्भपर्यन्तानि न हि निरात्मकं किञ्चित् भूतं व्यवहाराय अवकल्पते अतः मत्स्थानि मया आत्मना आत्मत्वेन स्थितानि अतः मयि स्थितानि इति उच्यन्ते तेषां भूतानाम् अहमेव आत्मा इत्यतः तेषु स्थितः इति मूढ मूढबुद्धीनाम् अवभासते अतः ब्रवीमि न च अहं तेषु भूतेषु अवस्थितः मूर्तवत् संश्लेषाभावेन आकाशस्यापि अन्तरतमो हि अहम् न हि असंसर्गी वस्तु क्वचित् आधेयभावेन अवस्थितं भवति अतः एव असंसर्गित्वात् मम न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः
न च मत्स्थानि भूतानि ब्रह्मादीनि पश्य मे योगम युक्तिम घटनम मे मम मम ऐश्वरम ईश्वरस्य इमं ऐश्वरम योगम आत्मनः याथात्म्यम् इत्यर्थः। तथा च श्रुतिः असंसर्गित्वात् असंगतां दर्शयति असंगो न हि सज्जते इति। इदं च आश्चर्यम् अन्यत् पश्य भूतभृत् असंगोऽपि सन् भूतानि बिभर्ति न च भूतस्थः भूतस्थः यथोक्तेन न्यायेन दर्शितत्वात् भूतस् भूतस्थात् भूतस्थ भूतस्थत्वानुपपत्तेः भूतस्थ भूतस्थत्व अनुपपत्तेः कथं पुनः उच्यते असौ मम आत्मा इति। विभज्य देहादिसङ्घातं तस्मिन् अहङ्कारम् अध्यारोप्य लोकबुद्धिम् अनुसरन् व्यपदिशति मम आत्मा इति। न पुनः आत्मनः आत्मा अन्यः इति लोकवत् अजानन्। तथा भूत भावनः भूतानि भावयति उत्पादयति वर्धयति इति वा भूत भावनः यथोक्तेन श्लोकद्वयेन उक्तम् अर्थं दृष्टान्तेन उपपादयन् आह। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। यथा लोके आकाशस्थितः आकाशे स्थितः नित्यं सदा वायुः सर्वत्र गच्छति इति सर्वत्र गः महान् परिमाणतः तथा आकाशवत् सर्वगते मयि अस्लंशे असंश्लेषेणैव स्थितानि इत्येवम् उपधारय विजानीहि। एवं वायुः आकाशे इव मयि स्थितानि सर्वभूतानि स्थितिकाले तानि सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। सर्वभूतानि कौन्तेय प्रकृतिं त्रिगुणात्मिकाम् अपरां निकृष्टां यान्ति मामिकां मदीयां कल्पक्षये प्रलयकाले पुनः भूयः तानि भूतानि उत्पत्तिकाले कल्पादौ विसृजामि उत्पादयामि अहं पूर्ववत्। एवम् अविद्यालक्षणाम् प्रकृतिं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् प्रकृतिं स्वां स्वीयाम् अवष्टभ्य वशीकृत्य विसृजामि पुनः पुनः प्रकृतितः जातं भूतग्रामं भूत समुदायम् इमं वर्तमानं कृत्स्नं समग्रम् अवशम् अस्वतन्त्रम् अविद्यादिदोषैः परवशीकृतं प्रकृतेः वशात् स्वभाववशात्। तर्हि तस्य ते परमेश्वरस्य भूतग्रामम् इमं विषमं विदधतः तन्निमित्ताभ्यां धर्माधर्माभ्यां सम्बन्धः स्यात् इति।
इदम् आह भगवान् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु न च माम् ईश्वरं तानि भूतग्रामस्य विषमसर्गनिमित्तानि कर्माणि निबध्नन्ति धनञ्जय तत्र कर्मणाम् असम्बन्धित्वे कारणम् आह उदासीनवत् आसीनं यथा उदासीनः उपेक्षकः क्वचित् तद्वत् आसीनम् आत्मनः अविक्रियत्वात् असक्तं फलासंगरहितम् अभिमानवर्जितम् अहं करोमि इति तेषु कर्मसु अतः अन्यस्यापि कर्तृत्वाभिमानाभावः फलासंगाभावश्च असम्बन्धकारणम् अन्यथा कर्मभिः बध्यते मूढः कोशकारवत् इत्यभिप्रायः तत्र भूतग्राममिमं विसृजामि उदासीनवदासीनम् इति च विरुद्धम् उच्यते इति तत्परिहार्थम् आह मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते मया अध्यक्षेण सर्वतः दृशिमात्रस्वरूपेण अविक्रियात्मना अध्यक्षेण मया मम माया त्रिगुणात्मिका अविद्यालक्षणा प्रकृतिः सूयते उत्पादयति सचराचरं जगत् तथा च मंत्रवर्णः एकः देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूताधिवासः साक्षी चेता केवलो निर्गुणश्च इति हेतुना निमित्तेन अनेन अध्यक्षत्वेन कौन्तेय जगत् सचराचरं व्यक्ताव्यक्तात्मकं विपरिवर्तते सर्वावस्थासु दृशीकर्मत्वाप दृशीकर्मत्व आपत्ति निमित्ता ही जगतः सर्वा प्रवृत्तिः अहम् इदं भोक्ष्ये पश्यामि इदं शृणोमि इदं सुखम् अनुभवामि दुःखम् अनुभवामि तदर्थम् इदं करिष्ये इदं न्यास्यामि इत्याद्या अवगति निष्ठा अवगत्यवसानैव यो अस्याध्यक्षः परमे व्योमन् इत्यादयश्च इत्यादयश्च मन्त्राः एतदर्थं दर्शयन्ति ततश्च एकस्य देवस्य सर्वाध्यक्षभूतचैतन्यमात्रस्य परमार्थतः परमार्थतः सर्वभोगानभिसम्बन्धिनः अन्यस्य चेतनान्तरस्य अभावे भोक्तुः अन्यस्य अभावात् किन्निमित्ता इयं सृष्टिः इत्यत्र प्रश्नप्रतिवचने अनुपपन्ने को अद्धा वेद कः इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः इत्यादि मंत्रवर्णेभ्यः दर्शितं च भगवता अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इति एवं मां नित्य शुद्ध बुद्ध मुक्त स्वभावं सर्वज्ञं सर्वजन्तूनाम् आत्मानम् अपि सन्तम् अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम् अवजानन्ति अवज्ञां परिभवं कुर्वन्ति मां मूढाः अविवेकिनः
मानुषीं मनुष्यसंबंधिनीं तनुं देहम् आश्रितम् मनुष्यदेहेन व्यवहरन् व्यवहरन्तम् इत्येतत् परं प्रकृष्टं भावं परमात्मतत्त्वम् आकाशकल्पम् आकाशादपि अन्तरतमम् अजानन्तः मम भूतमहेश्वरं सर्वभूतानां महान्तम् ईश्वरं स्वात्मानं ततश्च तस्य मम अवज्ञानभावनेन आहताः ते वराकाः कथम् मोघाशामोघकर्माणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः मोघाशाः वृथा आशाः आशिषः येषां ते मोघाशाः तथा मोघकर्माणः यानि च अग्निहोत्रादीनि तैः अनुष्ठीयमानानि कर्माणि तानि च तेषां भगवत्परिभवात् स्वात्मभूतस्य अवज्ञानात् मोघान्येव निष्फलानि कर्माणि भवन्ति इति मोघकर्माणः तथा मोघज्ञानाः मोघं निष्फलं ज्ञानं येषां ते मोघज्ञानाः ज्ञानम् अपि तेषां निष्फलम् एव स्यात् विचेतसः विगतविवेकाश्च ते भवन्ति इत्यभिप्रायः किञ्च ते भवन्ति राक्षसीं रक्षसां प्रकृतिं स्वभावम् आसुरीम् असुराणाञ्च प्रकृतिं मोहिनीं मोहकरीं देहात्मवादिनीं श्रिताः आश्रिताः छिन छिन छिनद्धि भिनद्धि और छिंदी छिनद्धि भिनद्धि पिब खाद परस्वम परस्वमपहर इत्येवं वदनशीलाः क्रूरकर्माणः भवन्ति इत्यर्थः असुर्यानाम ते लोकाः इति श्रुतेः ये पुनः श्रद्धधानाः भगवत् भक्तिलक्षणे मोक्षमार्गे प्रवृत्ताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु अक्षुद्रचित्ताः माम् ईश्वरं पार्थ दैवीं देवानां प्रकृतिं शम दम दया श्रद्धादिलक्षणाम् आश्रिताः सन्तः भजन्ति सेवन्ते अनन्यमनसः अनन्यचित्ताः ज्ञात्वा भूतादिं भूतानां व्यदादीनां प्राणिनां च आदिं कारणम् अव्ययम् कथम् सततं कीर्तयन्तो माम् यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं सर्वदा भगवन्तं ब्रह्मस्वरूपं मां कीर्तयन्तः यतन्तश्च इन्द्रियोपसंहारशमदमदया हिंसादिलक्षणैः धर्मैः प्रयतन्तश्च दृढव्रताः दृढं स्थिरम् अचाल्यं व्रतं येषां ते दृढव्रताः नमस्यन्तश्च मां हृदयेशयम् आत्मानं भक्त्या नित्ययुक्ताः सन्तः उपासते सेवन्ति ते केन प्रकारेण उपासते इत्युच्यते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन
बहुधा विश्वतो मुखम् ज्ञानयज्ञेन ज्ञानम् एव भगवद्विषयं यज्ञः तेन ज्ञानयज्ञेन यजन्तः पूजयन्तः माम् ईश्वरं च अपि अन्ये अन्याम् उपासनां परित्यज्य उपासते तच्च ज्ञानम् एकत्वेन एकमेव परं ब्रह्म इति परमार्थदर्शनेन यजन्तः उपासते केचित् च पृथक्त्वेन आदित्यचन्द्रादिभेदेन सह एव भगवान् विष्णुः अवस्थितः इति उपासते केचित् बहुधा अवस्थितः सः एव भगवान् सर्वतोमुखः विश्वरूपः इति तं विश्वरूपं सर्वतोमुखं बहुधा बहुप्रकारेण उपासते यदि बहुभिः प्रकारैः उपासते कथं त्वाम् एव उपासते इति अतः आह अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् अहं क्रतुः श्रौतकर्मभेदः अहम् एव अहं यज्ञः स्मार्तः किञ्च स्वधा अन्नम् अहम् पितृभ्यः यद्दीयते अहम् औषधम् सर्वप्राणिभिः यत् अद्यते तत् औषधशब्दशब्दितम् व्रीहियवादिसाधारणम् अथवा स्वधा इति सर्वप्राणिसाधारणम् अन्नम् औषधम् इति व्याध्यूपशमनार्थं भेषजम् मन्त्रः अहम् येन पितृभ्यः देवताभ्यश्च हविः दीयते अहमेव आज्यं हविश्च अहम् अग्निः यस्मिन् हूयते हविः सः अग्निः अहम् अहं हुतं हवनकर्म च किंच पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्सामयजुरेव च पिता जनयिता अहम् अस्य जगतः माता जनयित्री धाता कर्मफलस्य प्राणिभ्यः विधाता पितामहः पितुः पिता वेद्यं वेदितव्यं पवित्रं पावनम् ओङ्कारः ऋक् साम यजुः एव च किञ्च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिः कर्मफलम् भर्ता पोष्टा प्रभुः स्वामी साक्षी प्राणिनां कृताकृतस्य निवासः यस्मिन् प्राणिनः निवसन्ति शरणम् आर्तानां प्रपन्नानाम् आर्तिहरः सुहृत् प्रत्युपकारानपेक्षः सन् उपकारी प्रभवः उत्पत्तिः जगतः प्रलयः प्रलीयते अस्मिन् इति तथा स्थानं तिष्ठति अस्मिन् इति निधानं निक्षेपः कालान्तरोपभोग्यं प्राणिनां बीजं प्ररोहकारणं प्ररोहधर्मिणाम् अव्ययं यावत् संसारभावित्वात् अव्ययम् न हि अबीजं किञ्चित् प्ररोहति नित्यं च प्ररोहदर्शनात् बीजसन्ततिः न व्येति इति गम्यते किञ्च तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपामि अहम् आदित्यः भूत्वा कैश्चित् रश्मिभिः उल्बणैः अहं वर्षं
कैश्चित् रश्मिभिः उत्सृजामि उत्सृज्य पुनः निगृह्णामि कैश्चित् रश्मिभिः अष्टभिः मासैः पुनः उत्सृजामि प्रावृषि अमृतं चैव देवानां मृत्युश्च मर्त्यानां सत् यस्य यत् सम्बन्धितया विद्यमानं तद्विपरीतम् असच्च एव अहम् अर्जुन न पुनः अत्यन्तम् एव असत् भगवान् स्वयं कार्यकारणे वा सदसति ये पूर्वोक्तैः निवृत्तिप्रकारैः एकत्वपृथक्त्वादिविज्ञानैः यज्ञैः मां पूजयन्तः उपासते ज्ञानविदः ते यथा विज्ञानं मामेव प्राप्नुवन्ति ये पुनः अज्ञाः कामकामाः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ